ओम सरस्वती नमः। अद्य वयम् अस्मिन् वर्गे संस्कृतभाषायाः केषाञ्चित् विशेषाणां विषये चर्चां कुर्मः। प्रायः संस्कृतभाषायाः एव न सर्वासु भाषासु एते अंशाः वर्तन्ते। अयम् अंशः अथवा एते अंशाः भाषायाः सजीवतां वस्तुतः दर्शयति। या भाषा भाषिता भवति तस्याः विशेषः अयमस्ति। एतदंशद्वयं भवति वाचोयुक्तिः अथवा इडियमैटिक एक्सप्रेशन इति आङ्ग्लभाषायाम् उच्यते, मुहावरा इति हिन्दीभाषायां कथ्यते। सः अंशः। द्वितीयः अस्ति आभाणकम् अथवा प्रोवर्ब्स् इति आङ्ग्लभाषायाम् उच्यते, लोकोक्ति इति हिन्दीभाषायां च उच्यते। कथमेते भाषायाः स्वरूपं मम भाषितं स्वरूपं बोधयति इति चेत् एते सर्वे अस्माकं भाषणकाले सम्भाषणकाले स्वाभाविकतया प्रयोगाः भवन्ति। एतेषां प्रयोगाः भाषणस्य सौन्दर्यं वर्धयति। वस्तुतः एतेन अस्माकं भाषायाः सौन्दर्यं सजीवता च वर्धिता शोभा वर्धिता भवति। अतः एते तु भाषायाः सौन्दर्यांशे अन्तर्भूतम् इत्युच्यते। सर्वासु भाषासु अन्यासु नाम इदानीं लोके वर्तमानासु सर्वासु भाषासु एते अंशाः वर्तन्ते। भवन्तः सर्वेपि जानन्ति तादृशांशाः बहवः अस्माकं भाषितभाषासु दृश्यते। तादृशेषु प्रयोगेषु च अन्यासु भाषासु बहुधा चर्चाः अपि जायन्ते, किन्तु संस्कृतभाषायां तद्विषये महती चर्चा न दृश्यते। मन्ये प्रायः इयं भाषा तथा सजीवा न इति बहूनां मतमस्ति। तस्मात् स्यात् अस्मिन् विषये सर्वेषाम् उपेक्षाभावः। अतः अद्य वयं तस्मिन् विषये विचारं कुर्मः। तत्र आदौ वाचोयुक्तिः इत्यस्मिन् अंशे इडियमैटिक एक्सप्रेशन्स् इत्यस्मिन् अंशे वयं किञ्चित् चिन्तयामः। का नाम वाचोयुक्तिः? इडियमैटिक एक्सप्रेशन तत्र सामान्यतया अस्माकं भाषाप्रयोगेषु कस्यचन कार्यस्य बोधनार्थं केषाञ्चित् विशिष्टानां पदानाम् अथवा विशिष्टपदसमूहानां वा प्रयोगं कुर्मः। उदाहरणार्थम् आङ्ग्लभाषायां यथा ग्रासरूट् लेवल् इति वदामः। ग्रासरूट् लेवल् इत्यस्य अर्थः शाब्दिकः यः अर्थः सः भवति तृणमूलं। तादृश अर्थः शब्दशः जायते, किन्तु
यदा वयं तस्य प्रयोगं कुर्मः तदा ग्रास्रूट् लेवल् इत्यस्य अर्थः केवलं तृणस्य मूलम् इति न, किन्तु यः अत्यन्तम् अधः कार्यं करोति सः इत्यर्थे सः प्रयोगः भवति। इदं सर्वं भाषायां दैनिकप्रयोगेन, दैनन्दिनकार्येषु भाषायाः प्रयोगेन एतादृशप्रयोगाः उत्पन्नाः भवन्ति। अत एव संस्कृते एतादृशप्रयोगानाम् अस्तित्वविषये बहूनां वैमत्यम् अथवा आक्षेपः दृश्यते। बहवः एवं चिन्तयन्ति, संस्कृतभाषायाम् एतादृशप्रयोगाः एव न वर्तन्ते, यतः इयं भाषा न कदाचित् भाषिता भाषा नासीत्, अस्याः सामान्ये जीवने प्रयोगः नासीत्, अतः एव एतादृशप्रयोगाः अस्यां नासीत्। किन्तु तथा नास्ति। यदि वयं पश्यामः, बहवो प्रयोगाः ईदृशाः संस्कृतभाषायां वर्तन्ते। संस्कृतभाषातः एव अन्यासु भारतीयभाषासु तादृशप्रयोगाः बहवः कृताः दृश्यन्ते, स्वीकृताः दृश्यन्ते। यथा कूपमण्डूकः। कूपमण्डूकः इति प्रयोगः प्रायः सर्वासु भारतीयभाषासु वर्तन्ते। तत्समानः वा तथैव वा प्रयोगाः। तत्तु वस्तुतः संस्कृतस्य प्रयोगः कूपमण्डूकः इति। यः मण्डूकः कूपे तिष्ठति सः बाह्यं जगत् न जानाति, अतः तस्य बाह्यजगत् परिचयः नास्ति इत्यतः तादृशं जनमुद्दिश्य, नाम यः बाह्यजगद्विषये अत्यन्तम् अज्ञः, स्वस्मिन्नेव लोके सीमितः, तम् उद्दिश्य जनाः कूपमण्डूकः इति वदन्ति। अतः तादृशप्रयोगः वस्तुतः संस्कृतात् उत्पन्नः एव। अतः अस्यां भाषायां, संस्कृतभाषायां एतादृशप्रयोगाः बहवः वर्तन्ते। तर्हि अस्मिन् विषये एतावत्पर्यन्तं कुतः आचार्याणां दृष्टिः न गता? वस्तुतः अत्र कारणद्वयं भवितुमर्हति। एकम्, एतस्य वैशिष्ट्यरूपेण, नाम इदं किञ्चित् तादृशं विशिष्टं वस्तु यद् विषये विशेषेण अध्ययनं कर्तव्यम् इति विषये इदानीं यथा श्रद्धा वर्तते तादृशी श्रद्धा पूर्वस्मिन् काले न आसीत्। द्वितीयमस्ति, इदं वस्तु वस्तुतः प्रयोगविषयकः अस्ति इत्यतः साहित्यक्षेत्रे विशेषेण अध्येतव्यः अंशः आसीत्। तत्र च अलङ्कारादिषु प्रयोगेषु क्वचित् एतेषां विषये परामर्शः अपि कृतः वर्तते। आलङ्कारिकैः यथा प्रौढी इति प्रयोगे अस्य विषये चर्चा कृता, एवं कुन्तकेन वक्रोक्तिजीवितेऽपि पदपूर्वार्थवक्रता इत्यस्मिन् अंशे अस्य विषये चर्चा कृता दृश्यते। किन्तु तैः विशेषेण अस्मिन् विषये किमपि अधिकं न उक्तमस्ति। अतः पार्श्वे चर्चा तु जाता, किन्तु विशेषेण इदं किञ्चित् विशिष्टं वस्तु इति अत्र चर्चा न जाता। परस्मिन् काले यदा भाषाविदां दृष्टिः
एतादृशेषु प्रयोगेषु गतमासीत्। द्वौ संस्कृतज्ञौ विषयेऽस्मिन् परिश्रमं विहितवन्तौ। प्रथमतया तत्र पुल्लेल रामचन्द्रुडु महोदयेन अस्मिन् विषये कार्यं कृतं। तथैव रङ्गनाथशर्मावर्येण च अस्मिन् विषये कार्यं विहितं दृश्यते। तत्र अस्य नाम इडियोमेटिक् एक्स्प्रेशन् इत्यस्य नामकरणविषये चर्चा कृता वर्तते। पुल्लेल रामचन्द्रुडु महोदयेन वचो विच्छित्तिः इति अस्य नामकरणं कृतं। विच्छित्तिः नाम सौन्दर्यं, वाक्सौन्दर्यम् इत्यर्थः तस्य शब्दस्य। एवं वाचः सौन्दर्यदायकं वस्तु इत्यर्थेन तैः तथा नामकरणं कृतं। पण्डितरङ्गनाथशर्मवर्येण वाचोयुक्तिः इत्यस्य नामकरणं कृतं। तन्नाम्ना इदम् उच्यते। यतः भाष्यादिषु वाचोयुक्तिः इति प्रयोगः विशेषवाग्विन्यासः इत्यर्थे वर्तते। अतः तन्नाम्नि तैः अस्य व्यवहारः कृतः। वयमिदानीं सामान्यतया वाचोयुक्तिः इति अंशमेव अथवा वाचोयुक्तिः इति पदमेव स्वीकृत्य अत्र व्यवहारं कुर्मः। यतः तत् किञ्चित् युक्ततरं भाति, वक्तुमपि सौकर्यं तत्रैव अस्ति इत्यतः वाचोयुक्तिः इति अस्मिन् अस्य नामकरणं वयम् इदानीं कुर्मः। एवं वाचोयुक्तयः संस्कृते बहवो वर्तन्ते। तत्र बहुधा भेदाः दृश्यन्ते। सामान्यतया वाचोयुक्तीनां विषये इदं वक्तव्यम्। अन्याभ्यः भाषाभ्यः संस्कृतस्य यद् वैशिष्ट्यं तद्भवति वृत्तयः। संस्कृते पञ्चवृत्तयः वर्तन्ते। कृत्, तद्धित, समास, एकशेष, सनाद्यन्तः इति पञ्चधा वृत्तयः वर्तन्ते। वृत्तयः नाम बहुविधानाम् अर्थबोधकानां शब्दानाम् एकीकरणेन एकार्थबोधकशब्दनिर्माणं वस्तुतः वृत्तीनाम् उद्देश्यं तदस्ति। एवं पञ्चवृत्तयः प्रायः संस्कृतभाषायामेव वर्तन्ते। समासस्तु अन्यासु भाषासु अपि दृश्यते, किन्तु कृतधितादयो वृत्तयः अन्यत्र अल्पाः एव वर्तन्ते। एतादृशानां वृत्तीनां प्रयोगात् संस्कृते बहुविधानां वाचोयुक्तीनां निर्माणं जातमस्ति। अतः तादृशाः केचन प्रयोगाः उदाहरणार्थम् इदानीं वयं पश्यामः। पाणिनीये व्याकरणे समासादिविधानेषु केचन वाचोयुक्तयः योजिताः वर्तन्ते। तत्र पात्रे समितादयः, पात्रे समितादयश्च इति सूत्रेण पात्रे समितादयः शब्दाः तेषां समासः विहितः वर्तते। तस्मिन् पात्रे समितः इत्यादि शब्दाः वर्तन्ते। तस्य अर्थः भवति पात्रे आगतः इत्यर्थः। नाम यदा भोजनार्थं स्थाली स्थाप्यते तस्मिन् काले उपागतः। वस्तुतः अत्र निन्दा गम्यते। अयं कार्यकालेषु नैव आगच्छति, यदा भोजनकालः तदा एव आगच्छति इत्यर्थः तस्य शब्दसमूहस्य भवति। अतः इदं तु वस्तुतः स्वशब्दार्थं त्यक्त्वा अन्यार्थं बोधयति,
तत्रापि निन्दारूपस्य अधिकस्य बोधनमस्ति इत्यतः इदं वाचोयुक्तिः इति वक्तुं शक्नुमः। एवम् अन्यदस्ति अत्रैव गेहे शूरः। गृहे अयम् अत्यन्तं शूरः, न बहिः इति तस्य तात्पर्यम्। अतः अत्रापि निन्दा गम्यते। प्रायः वाचोयुक्तेषु बहुषु निन्दार्थकाः वर्तन्ते। एवम् अन्यदेकं पाणिनीयसूत्रमस्ति समासविधायकं क्षेपे, तत्र निन्दायां भवति। पांक्षेण क्षेपे इति सूत्रं, तेन तीर्थकाकः इति शब्दः समासः निष्पन्नः भवति। सः समासः यत्र वस्तुतः अर्थः अस्ति, यथा तीर्थे काकः एकत्र न तिष्ठति तद्वत् इतस्ततः भ्रमति, अयमपि तादृशः यः एकत्र न तिष्ठति इति तादृशः अर्थः अस्य अस्ति। अतः अत्रापि निन्दारूपार्थः अस्ति इत्यतः इदमपि वस्तुतः वाचोयुक्तिः एव। एवं समासप्रकरणे अन्यत्रापि वर्तते। खट्वा क्षेपे, खट्वारूढः, खट्वामारूढः। वस्तुतः पूर्वस्मिन् काले अध्ययनात् परं गुरोः अनुज्ञां विना खट्वायां शयनं निषिद्धमस्ति। यः तथा करोति सः खट्वारूढः इत्युच्यते। सः वस्तुतः दुष्टः इत्यर्थः। धूर्तः दुष्टः इत्यर्थे सः प्रयोगः। अत्र खट्वायां रूढः आरूढः इति व्यस्ते सति तादृशी निन्दा न गम्यते। यदा समासः क्रियते तदा निन्दा गम्यते। अतः अयमपि वस्तुतः वाचोयुक्तिः एव। एवं बहुत्र समासेषु वयं तथा वाचोयुक्तिं द्रष्टुं शक्नुमः। केवलं निन्दा एव न, अन्यदपि नाम प्रशंसा अपि वस्तुतः गम्यते। तादृशै वाचोयुक्तयः अपि वर्तन्ते। यथा पुङ्गवः। पुङ्गवः इत्यत्र पुङ्गौः इत्यर्थः वस्तुतः शब्दशः गम्यते, किन्तु एते शब्दाः पुङ्गवशब्दः वस्तुतः पूजायां प्रयुक्तः वर्तते। एवं मुनिपुङ्गवः इत्यादिषु समासेषु यदा पुङ्गवशब्दः प्रयुक्तः भवति तदा सः पूजार्थं गमयति। अतः सः अपि शब्दः वाचोयुक्तः। इदानीं वयम् आभाणकानां विषये चर्चां कुर्मः। आभाणकं नाम लोकभाषायां लोकोक्ति कहावत् इत्येवं हिन्दीभाषायां प्रवर्ब इति आङ्ग्लभाषायां च व्यवह्रियते। ते वस्तुतः वाक्यानि भवन्ति। वाक्यानि वा श्लोकार्थ वा भविष्यन्ति, यत्र कस्यचित् विशिष्टस्य तत्त्वस्य अत्यन्तं संक्षेपेण निरूपणं, तदपि अत्यन्तं चमत्कारतया निरूपणं कृतमस्ति, काव्यात्मकतया निरूपणं कृतं दृश्यते। तत्र तस्य वाक्यस्य यः अर्थः, तस्य अर्थस्य तु प्राधान्यम् अत्यन्तम् अल्पं भवति। तस्मात् वाक्यार्थात् यः अर्थः बुध्यते अथवा यस्य कस्यचित् प्रसङ्गस्य स्मरणं जायते, तेनैव वस्तुतः मुख्यः अर्थः प्रकृते विद्यमानः मुख्यः अर्थः स्पष्टः भवति। तादृशं भवति आभाणकम् अथवा प्रोवर्ब इति उच्यते। यथा उदाहरणं पश्यामः। मृग्यमाणलता पादयोः प्रोताः
इति संस्कृतभाषायाम् आभाणकं वर्तते। प्रायः केरले मलयाळभाषायामपि तुल्यतया एकम् आभाणकं वर्तते, तेडियवळ्ळि कालिच्चुट्टि। अत्र शब्दशः अर्थः भवति यस्या कस्याश्चित् लतायाः अन्वेषणं कुर्वन् वनं गतः तस्य पादे एषा लता लग्ना। किन्तु अस्य शब्दशः यः अर्थः तदतिरिक्तः कश्चन विशिष्टः अर्थः अस्ति। यदा वयं कस्यचित् वस्तुनः अन्वेषणं कुर्मः, अन्विष्यमानवस्तु अस्मत् समीपमेव यदा आगच्छामः तदा एव अयं प्रयोगः भवति। एतेन यद् अन्विष्यते तस्य अत्यन्तं सरलतया प्राप्तिः गम्यते। अतः इयम् आभाणकछटाम् आवहति, वस्तुतः आभाणकमेव। एतादृशवाक्यानि एव लोके आभाणकम् इति नाम्ना प्रसिद्धं भवति। संस्कृतभाषायामपि एतादृशानां वाक्यानां बाहुल्यं दृश्यते। किन्तु अत्र काचित् समस्या वर्तते। यद्यपि वयम् ईदृशं बहु जानीमः, बहुधा एते अंशाः सुभाषितादीनाम् अङ्गतया वा अथवा काव्यादीनाम् अङ्गतया वा अस्माभिः स्वीकृतं वर्तते। सुभाषितेषु यदि वयं पश्यामः तर्हि आभाणकछटां वहन्त्यः पङ्क्तयः बह्व्यः वर्तन्ते। यद्यपि तत्र आभाणकत्वम् अस्ति, किन्तु यदा सुभाषितस्य अङ्गं भवति अथवा सुभाषितरूपेण भवति तदा तस्य आभाणकत्वं न भवति। यतः मूलतया स्वभावतया आभाणकस्य सुभाषितस्य च कार्यं भिन्नं। सुभाषितानि सद्बुद्धि उपदेशाय, बुद्धि उपदेशाय प्रवृत्तानि वर्तन्ते। आभाणकं तु तथा विशिष्टम् उद्देश्यं निर्वोढुं न प्रवृत्तं। तत्तु स्वाभाविकतया विद्यमानस्य कस्यचन प्रसङ्गस्य विवरणार्थं प्रवृत्तमस्ति। अतः सुभाषितेषु यद्यपि आभाणकतुल्यानि वाक्यानि भवन्ति, किन्तु सुभाषिताङ्कतया तानि न आभाणकानि। किन्तु स्वातन्त्र्येण यदा तानि प्रयुक्तानि भवन्ति तर्हि तानि आभाणकानि एव भवन्ति। एवं शास्त्रेषु अन्यत् भवति न्याय्यम् इत्युच्यते, लौकिकन्यायानि। तान्यपि प्रायः आभाणकसदृशानि दृश्यन्ते, किन्तु तान्यपि वस्तुतः आभाणकानि न। तत्र केषुचित् आभाणकत्वं स्यात्, किन्तु सर्वाण्यपि तादृशानि न भवन्ति। तत्रापि लौकिकन्यायानाम् उद्देश्यमस्ति कस्यचन प्रसङ्गस्य स्पष्टप्रतीतिः, किन्तु तत्र लौकिकन्यायेषु काचित् कथा वा अथवा कश्चन प्रसङ्गः विशिष्टः वर्तते, यदाश्रित्य तानि तद्गताम् अर्थं बोधयति। आभाणकेषु वस्तुतः तादृशमपि किञ्चित् न वर्तते। तत्तु तस्मिन् प्रसङ्गे, विद्यमाने प्रसङ्गे स्व अर्थं बोधयित्वा स्वव्यङ्ग्यम् अर्थमपि बोधयित्वा निवृत्ताः भवन्ति। तत्र कदाचित् विशेषार्थप्रतिपादनं स्यात्, किन्तु विशेषार्थप्रतिपादनमेव कर्तव्यम् इति आभाणकानां धर्मः न। अतः आभाणकानि वस्तुतः
प्रसङ्गशोभां वर्धयति, भाषाशोभां वर्धयति, तत्र वाक्सौन्दर्यं वर्धयति इत्येव मुख्यतया करिष्यन्ति। अधिकार्थभानं तु आंशिकतया तत्र करिष्यन्ति। अतः सुभाषितादपि लौकिकन्यायादपि आभाणकानि भिन्नानि वर्तन्ते। संस्कृते कतिपयानाम् आभाणकानाम् उदाहरणानि विशिष्य यानि शास्त्रग्रन्थेषु अपि प्रयुक्तानि दृश्यन्ते तदिदानीं वयं पश्यामः। तत्र शङ्करभाष्यग्रन्थे प्रसिद्धः अस्ति अर्के चेत् मधुविन्देत किमर्थं पर्वतं व्रजेत्। इदं क्वचित् सुभाषितस्य अङ्गतया क्वचित् श्रुतमस्ति, अन्यत्रापि श्लोकाङ्गतया श्रुतमस्ति। किन्तु यदा भाष्यकारेण एतावन्मात्रं तत्र प्रसङ्गे उद्धरति तदा इदं तु आभाणकरूपमेव भवति। अर्के चेत् मधुविन्देत किमर्थं पर्वतं व्रजेत्। नाम वस्तु यदि अस्माकं समीपे वर्तते तदर्थं बहुदूरं न गन्तव्यम् इति। अतः अयं प्रयोगः वस्तुतः आभाणकमेव। एवमेव महाभाष्यग्रन्थे अन्यदेकं वर्तते। तत्र वस्तुतः बहूनि आभाणकानि वर्तन्ते महाभाष्ये। प्रायः प्रतिपदं वयं पश्यामः तादृश आभाणकशोभां वहन्तः वाक्याः दृश्यन्ते। किन्तु उदाहरणार्थं किञ्चित् दर्शयामि। तत्र ऋक्सूत्रे भाष्ये भाष्यकारेण उच्यते सैषा महतो वंशस्तम्भेन लट्वानुकृष्यते। अत्र प्रसङ्गः एवमस्ति, ऋक् इति सूत्रे ऋकारग्रहणं न कर्तव्यम् इति वदन् तदर्थं सूत्रभेदं करोति। तदा भाष्यकारः अनेन आभाणकेन तस्य समाधानं दीयते। अस्य अर्थः अस्ति महता वंशस्तम्भेन, अतिबृहत् वंशस्तम्भः अस्ति, तदादाय महता क्लेशेन लट्वा नाम अत्यन्तं लघुफलविशेषः, तस्य आकर्षणं। नाम प्रयत्नः अधिकः वर्तते, फलं तु अत्यन्तं तुच्छम्। अतः तादृशप्रयासः न कर्तव्यः। एतद्बोधनाय इदं वाक्यं प्रयुक्तमस्ति। वस्तुतः इदमपि आभाणकमेव। यतः अस्माभिः सामान्यवाक्ये सामान्यभाषणकाले एतादृशानां प्रयोगं वयं कुर्मः। अतः अस्यापि वाक्यस्य आभाणकत्वमस्ति। तद्वदेव अन्यदेकं वाक्यमस्ति न हि सर्पन्ति गोधा सर्पणादहिर्भवति। तत्र शब्दस्य अनुवृत्तिविषये वदन् इदं वाक्यं वदति। नाम गोधा नाम जन्तुविशेषः, सोऽपि सर्पन्ति नाम यथा सर्पः गच्छति तद्वत् गच्छति, एकस्मात् अन्यत् प्रदेशं गच्छति। तावता तस्य सर्पत्वं न भवति, सः सर्पः इति न कथ्यते जनैः। अतः यत्र शब्दः एकस्मिन् अर्थे प्रयुक्तः सः देशान्तरं गच्छति चेदपि तस्मिन्नेव अर्थे भविष्यति, अर्थान्तरं तस्य न भवति इत्येतस्मिन् अर्थे अयं प्रयोगः कृतः। अतः इदमपि वस्तुतः आभाणकमेव इत्येव वयं वक्तुं शक्नुमः। न केवलं वृत्तिषु एव वाचोयुक्तयः वर्तन्ते, अपि तु अन्येषु प्रयोगेषु अपि वाचोयुक्तयः भवन्ति। यथा आगमयस्व तावत्, तस्य अर्थः भवति प्रतीक्षां कुरु, त्वरां मा कुरु इति। अत्र आपूर्वगमधातोः
आत्मनेपदं विहितमस्ति आगमे क्षमायाम्। एवं क्षमाबोधनार्थं तत्र आत्मनेपदप्रयोगः कृतः। अतः आगमेस्व इति वस्तुतः प्रयोगः एव भवति। एवं प्रहासे च मन्योपपदे मन्यतेरुत्तमः इति पदप्रयोगेन उत्तममध्यमयोः परस्परं व्यत्ययेन एहि मन्यसे ओदनं भोक्ष्यसे इति। एवं प्रयोगेन अपि तत्र अन्यः अर्थः गच्छति, तत्र उपहासः भवति। अतः अयं प्रयोगः अपि वस्तुतः वाचोयुक्तितुल्यः एव अस्ति। एवमेव तत्र भवान् तत्र भवति इत्यादयः प्रयोगाः अपि वाचोयुक्तयः एव पूजार्थकेषु वर्तन्ते। बहुषु नाटकादिषु भवद्भिः द्रष्टुं शक्यते। एवं यदि वयं पश्यामः तर्हि वस्तुतः वाचोयुक्तयः नाम संस्कृते वर्तते, तत्र च लक्षणया व्यञ्जनया वा अर्थान्तरस्य बोधः भवति। तादृशपदसमुदायः वाचोयुक्तयः इति वयं वक्तुं शक्नुमः। एवं सामान्येन अन्यदेकम् आभाणकमस्ति, आम्रान् पृष्टे कोविदारान् आचष्टे इति। अस्य अर्थः अस्ति, आम्रवृक्षविषये यदा पृष्टं तदा कोविदारस्य विषये उत्तरं दत्तं। नाम एकस्मिन् विषये पृष्टे अन्यदुत्तरं ददाति। मलयाळभाषायाम् एतत्तुल्यम् अन्यदेकं वर्तते, अरियत्र वयरन्याडि इति प्रयोगः। नाम अत्र यः विषयः पृष्टः तदतिरिच्य अन्यस्य विषये उत्तरं ददाति। एतादृशप्रयोगाः वस्तुतः आभाणकान्येव भवन्ति। एवं भगवद्गीतायां कतिपयवाक्यान्यपि आभाणकतुल्यानि भवन्ति। यथा यो यच्छ्रद्धः स एव सः। एवं परस्परं भावयन्तः श्रेयः परमवाप्नुहि इत्यादि वाक्यानि वयम् अन्यस्मिन्नपि प्रसङ्गेषु यथेष्टं प्रयुञ्ज्महे इत्यतः तत्र तेषां ये अर्थाः वास्तविकाः तदतिरिक्तस्य कस्यचन अर्थस्यापि बोधः जायते इति एतेषामपि आभाणकत्वं भवति। एवम् आभाणकानामपि सामान्यतया परिचयः अत्र दत्तः। एतेन इदं तु स्पष्टं भवति यत् अन्यभाषाः इव, अन्याः जीवन्त्यः भाषाः इव संस्कृतभाषा अपि पूर्वमपि इदानीमपि जीवन्ति एव वर्तन्ते। तेषां यादृशवस्तूनि वर्तन्ते तादृशवस्तूनि अस्यामपि भाषायां वर्तन्ते। अतः एतत् अत्यन्तं सजीवभाषा, अत्यन्तं समृद्धा भाषा, अत्यन्तं पुष्टा भाषा एव वर्तन्ते इति उक्त्वा अहं विरमामि। नमस्कारः।